प्रधानमंत्री नरेन्द्र मोदी अद्य करिष्यति प्रथम भारत मध्येशिया शिखर सम्मेलनस्य अध्यक्षताम्। आभासीय माध्यमेन आयोज्यमाने सम्मेलने कजाकस्तान, किर्गिस्तान, तुर्कमेनिस्तान, उज्बेकिस्तान, ताजिकिस्तान इत्येतेभ्यः देशेभ्यः राष्ट्राध्यक्षाः सम्मिलिताः भविष्यन्ति। देशे ह्यः गर्वेत्साह रूपेण आमानितः 370वां गणतंत्र दिवसः। राजपथे अवलोकितानि देशस्य सैन्य शक्ति संभृतस्य सांस्कृतिक विविधतायाः च दृश्यानि। रूस, इजराइल, श्रीलंका समेत्य नैकेः देशेः गणतंत्र दिवसस्य प्रदत्ताः शुभकामनाः। उत्तर प्रदेश विधानसभा निर्वाचनस्य चतुर्थ चरणस्य अधिसूचना अद्य प्रख्यापयिष्यते। उत्तर प्रदेश विधानसभा निर्वाचनस्य प्रचारार्थं सर्वाणि दलानि पूर्ण शक्त्या कार्याणि कुर्वन्ति। भाजपा दलस्य वरिष्ठ नेता अमित शाह, राजनाथ सिंह, दलाध्यक्ष जेपी नड्डा करिष्यन्ति प्रचारः। प्रशासनं जनवरी मासस्य 31 दिनांके सर्वदलीय उपवेशनम् आकारितवत्। आयव्यय सत्रस्य कार्यान्वयनं सुचारु रूपेण सुनिश्चितार्थं उपवेशनम् आकारितम्। अमेरिका देशेन यूक्रेन सीम्नोपरि प्रकट संकटे रूस देशस्य अभियाचनासु औपचारिकं उत्तरं दत्तम्। ब्लिंकेन इति एतेन कथितं यत् परस्पर विवादान शांतिपूर्ण रीत्या समायोजयितुं कूटनीतिक प्रयासाः करिष्यन्ते। अभिवादे, अहम स्मिरिचा, अत्र भवतां भवतीनां च स्वागतम्। डीडी न्यूज वार्ता प्रसारणेस्मिन् अथ वार्ताः। आभासीय माध्यमेन नरेन्द्र मोदी अद्य भारत मध्य एशिया शिखर सम्मेलनस्य प्रथम सभायाः अध्यक्षत्वं करिष्यति। सभायां कजाकस्तान, किर्गिस्तान, तजाकिस्तान, तुर्कमेनिस्तान, उज्बेकिस्तान आदि देशानां राष्ट्रपतयः सह भागित्वं करिष्यन्ति। भारत मध्येशियायाः शीर्ष नेतृणाम् एषा प्रथमा सभा वर्तते। सम्मेलनमिदं मध्य एशिया भारतयोः सहयोगस्य प्रतिबिम्बम् इवास्ति। अस्मिन् सम्मेलने भारत मध्य एशियायोः सम्बन्धान् अतोपि सुदृढीकर्तुं विमर्शः करिष्यते। प्रशासनेन संसदि आय व्ययक सत्रं सुनिश्चेतुं अस्य मासस्य 31 दिनांके सर्वदलीय सभा आहूता अस्ति। संसदीय कार्यमंत्री प्रहलाद जोशी एतां सभां आहूतवान्। सभायाः क्रियान्वयनम् आभासीय माध्यमेन एव करिष्यते। राष्ट्रपतिः रामनाथ कोविन्दः प्रातः 11 द्वयोः सदनयोः संयुक्त सभां संबोधयिष्यति। वित्तमंत्री निर्मला सीतारमणा च फरवरी मासस्य 1 आय व्ययकपत्रं प्रस्तोष्यति। वित्त विधेयकस्य प्रथमं चरणं अग्रिम मासस्य 11 यावत् संचलिष्यति। मासोपरांतं द्वितीयं चरणं मार्च मासस्य 14 प्रारप्स्यते। उत्तर प्रदेशस्य विधानसभा निर्वाचनस्य चतुर्थ चरणाय अद्य नामांकन प्रक्रिया प्रारप्स्यते। प्रदेशे 7 10 फरवरीतः 7 मार्चं यावत् मतदानं भविष्यति। चतुर्थ चरणस्य निर्वाचने 9 जनपदेषु आहत्य 59 क्षेत्रेषु फरवरी मासस्य 23 दिनांके मतदानं भविष्यति। एतेषु पीलीभीत, लखीमपुर खीरी, सीतापुर, लखनऊ, हरदोई, उन्नाव, रायबरेली, फतेहपुर, बांदा जनपदं च सम्मिलितम् अस्ति। फरवरी मासस्य 3 दिनांकं यावत् नामांकनं कर्तुं शक्यते। नामांकनं निरीक्षणं च फरवरी मासस्य 4 दिनांके करिष्यते।
सप्त फरवरीं यावत् प्रत्याशिनः स्वनामांकनं निरस्तीकर्तुं शक्ष्यन्ति। मतगणना च मार्च मासस्य दशमतिथौ भविष्यति। तत्रैव राज्ये प्रथमचरणाय अद्य नामांकनं प्रति स्वीकर्तुं तिथिः वर्तते। तदुपरांतम् एव निर्वाचनस्य मुख्य स्वरूपः स्पष्टः भविष्यति। निरीक्षणानन्तरगतं 58+6 शतासनेषु नामांकनं समीचीनं संदृष्टम्। अस्मिन् चरणे अनुसूचित जातये सुरक्षित नवासनेषु 58 आसनेषु फरवरी मासस्य दशमतिथौ मतदानं भविष्यति। भारतीय जनता पार्टी इति दलेन उत्तराखंड विधानसभा निर्वाचनाय नव प्रत्याशीनां द्वितीया सूची प्रकाशिता। केदारनाथ विधानसभा आसनात् शैला रानी रावत, रानीखेत आसनात् प्रमोद नैनवालः, लालकुवातः मोहन सिंह बिष्टः, हल्द्वानी विधानसभा आसनात् जोगेन्द्र पाल सिंह रौटेला प्रत्याशिनः भविष्यन्ति। भाजपा दलेन गोवा प्रदेशस्य निर्वाचनाय 6 प्रत्याशीनां द्वितीया सूची प्रकाशिता। दलेन बिचोलियम क्षेत्रतः राजेश तुलसी दास पाटनेकरः, सेंट क्रूज क्षेत्रतः एंटोनियो फर्नांडिसः, कुम्बुरजुआ विधानसभा क्षेत्रतः जनिता पांडुरंग मडकायकरः च निर्वाचन रणाय चिताः। अवधेयास्पदमिदं यत् गोवा प्रदेशे फरवरी मासस्य 14 दिनांके निर्वाचनं भविष्यति। कांग्रेस दलेन उत्तराखंड प्रदेशस्य निर्वाचनाय 10 प्रत्याशीनां एका अन्या सूची प्रकाशिता। दलेन लालकुआ विधानसभा क्षेत्रतः हरीश रावतः, रामनगर क्षेत्रतः महेंद्र पाल सिंह, रुड़की विधानसभा क्षेत्रतः यशपाल राणा, हरिद्वारस्य ग्रामीण क्षेत्रात् अनुपमा रावतः च चिताः। अमेरिका देशेन यूक्रेन सीम्नोपरि प्रकट संकटे रूस देशस्य अभियाचनासु औपचारिकं उत्तरं दत्तम्। ब्लिंकेन इति एतेन कथितं यत् परस्पर विवादान शांतिपूर्ण रीत्या समापयितुं कूटनीतिक प्रयासः करिष्यन्ते। तेन अमेरिका नागरिकाः यूक्रेनं त्यक्तुं अपि प्रार्थिताः। नाटो पक्षतः अपि स्वलिखितं उत्तरं रूसदेशाय प्रेषितम्। रूसदेशेन नाटो सैन्य संधेः विस्ताराय सुरक्षायै च सम्बद्ध विषयान् उपरि स्वचिन्ता प्रकटिता। जर्मनी देशेपि गणतंत्र दिवसः आमानितः। म्यूनिख स्थिते भारतीय महावाणिज्य दूतावासे समायोजिते समारोहे भारतस्य महावाणिज्य दूतेन मोहित यादवेन प्रोक्तं यत् संवैधानिक लोकतंत्र रूपेण देशस्य यात्रा गौरवास्पदा वर्तते। तेन देशवासीनां एकतायाः महत्वं प्रतिपादितम्। डॉक्टर लता देसाई वर्यायै पद्मश्री पुरस्कार सम्मान प्रदानस्य घोषणा अभवत्। दूरदर्शनेन साकं वार्तायां डॉक्टर लतया प्रोक्तं यत् पुरस्कारोयम् आदिवासी समाजस्य कल्याणाय महिला सशक्तीकरणाय कार्यरतानां महिलाभ्यः वर्तते। मुझे मीन्स डॉक्टर लता देसाई को नहीं मिल रहा है, लेकिन ये अवार्ड तो हमारे साथ जो ये ट्राइबल आदिवासी ग्रामीण विस्तार में सर्वांगी विकास के लिए जो जुटे हुए हैं और महिला सशक्तिकरण काम के लिए भी कई महिलाएं हमारे साथ काम करी रही है, ये दोनों संस्थाओं के जो निष्ठावान सहकार्यकर है उसको मिल रहा है। संस्कृत भाषायाः सम्मानं काशी नगर्यां संवर्धितम्। तमेव सम्मानं अतोपि संवर्धयितुं भारत प्रशासनेन वशिष्ठ त्रिपाठी वर्यं पद्मभूषण पुरस्काराय नामितम्। प्रातः कालादेव एतं सम्मानयितुं जनाः त्रिपाठी वर्यस्य आवासस्थले गताः। अस्माकं सहयोगिना तेन सह संपर्कः साधितः। यत् सर्वकारैः सम्मानितम् तेन सम्मानेन मदीयः सम्मानस्तु जातः एव
मत्तः साकं सर्वेषां संस्कृतविदां संस्कृतज्ञानिनां सम्मानं जातं यतो हि न हि मदीयः एष सम्मानः अपितु मदधीत विद्याया एव एतत् सम्मानम्। वेस्ट इंडीज दलस्य विरुद्धं अग्रिम मासे क्रीड्यमानायै श्रृंखलायै भारतीय दलस्य सूची प्रकाशिता। रोहित शर्मा दलस्य नेतृत्वं करिष्यति, तत्रैव कुलदीप यादवः प्रत्यागतः, बुमराह शमी च विश्रामं करिष्यतः। वार्ता संस्करणमेतत् सम्पद्यते धुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।